श्रीगणेशाय नमः। अथ श्रीकृष्ण द्वादश नाम स्तोत्रम्। किं ते नाम सहस्रेण विज्ञातेन तवार्जुन, तानि नामानि विज्ञाय नरः पापै प्रमुच्यते। प्रथमं तु हरिं विन्द्यात्, द्वितीयं केशवं तथा, तृतीयं पद्मनाभं च, चतुर्थं वामनं स्मरेत्। पंचमं वेदगर्भं तु, षष्ठं च मधुसूदनं, सप्तमं वासुदेवं च, वराहं चाष्टमं तथा, नवमं पुण्डरीकाक्षं, दशमं तु जनार्दनं, कृष्णमेकादशं विन्द्यात्, द्वादशं श्रीधरं तथा। एतानि द्वादश नामानि विष्णुप्रोक्ते विधीयते। सायं प्रातः पठे नित्यं, तस्य पुण्यफलं शृणु। चान्द्रायण सहस्राणि, कन्यादानशतानि च, अश्वमेध सहस्राणि, फलं प्राप्नोत्यसंशयः। अमायां पौर्णमास्यां च, द्वादश्यां तु विशेषतः। प्रातः काले पठे नित्यं, सर्वपापैः प्रमुच्यते। किं ते नाम सहस्रेण विज्ञातेन तवार्जुन, तानि नामानि विज्ञाय नरः पापै प्रमुच्यते। प्रथमं तु हरिं विन्द्यात्, द्वितीयं केशवं तथा, तृतीयं पद्मनाभं च, चतुर्थं वामनं स्मरेत्। पंचमं वेदगर्भं तु, षष्ठं च मधुसूदनं, सप्तमं वासुदेवं च, वराहं चाष्टमं तथा, नवमं पुण्डरीकाक्षं, दशमं तु जनार्दनं, कृष्णमेकादशं विन्द्यात्, द्वादशं श्रीधरं तथा। एतानि द्वादश नामानि विष्णुप्रोक्ते विधीयते। सायं प्रातः पठे नित्यं, तस्य पुण्यफलं शृणु। चान्द्रायण सहस्राणि, कन्यादानशतानि च, अश्वमेध सहस्राणि, फलं प्राप्नोत्यसंशयः। अमायां पौर्णमास्यां च, द्वादश्यां तु विशेषतः। प्रातः काले पठे नित्यं, सर्वपापैः प्रमुच्यते। किं ते नाम सहस्रेण विज्ञातेन तवार्जुन, तानि नामानि विज्ञाय नरः पापै प्रमुच्यते। प्रथमं तु हरिं विन्द्यात्, द्वितीयं केशवं तथा, तृतीयं पद्मनाभं च, चतुर्थं वामनं स्मरेत्। पंचमं वेदगर्भं तु, षष्ठं च मधुसूदनं, सप्तमं वासुदेवं च, वराहं चाष्टमं तथा, नवमं पुण्डरीकाक्षं, दशमं तु जनार्दनं, कृष्णमेकादशं विन्द्यात्, द्वादशं श्रीधरं तथा। एतानि द्वादश नामानि विष्णुप्रोक्ते विधीयते। सायं प्रातः पठे नित्यं, तस्य पुण्यफलं शृणु। चान्द्रायण सहस्राणि,
कन्यादानशतानि च अश्वमेधसहस्राणि फलं प्राप्नोत्यसंशयः अमायां पौर्णमास्यां च द्वादश्यां तु विशेषतः प्रातः काले पठे नित्यं सर्वपापैः प्रमुच्यते किं ते नाम सहस्रेण विज्ञातेन तवार्जुन तानि नामानि विज्ञाय नरः पापैः प्रमुच्यते प्रथमं तु हरिं विन्द्यात् द्वितीयं केशवं तथा तृतीयं पद्मनाभं च चतुर्थं वामनं स्मरेत् पंचमं वेदगर्भं तु षष्ठं च मधुसूदनं सप्तमं वासुदेवं च वराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं कृष्णमेकादशं विन्द्यात् द्वादशं श्रीधरं तथा एतानि द्वादश नामानि विष्णुप्रोक्ते विधीयते सायं प्रातः पठे नित्यं तस्य पुण्यफलं शृणु चान्द्रायणसहस्राणि कन्यादानशतानि च अश्वमेधसहस्राणि फलं प्राप्नोत्यसंशयः अमायां पौर्णमास्यां च द्वादश्यां तु विशेषतः प्रातः काले पठे नित्यं सर्वपापैः प्रमुच्यते किं ते नाम सहस्रेण विज्ञातेन तवार्जुन तानि नामानि विज्ञाय नरः पापैः प्रमुच्यते प्रथमं तु हरिं विन्द्यात् द्वितीयं केशवं तथा तृतीयं पद्मनाभं च चतुर्थं वामनं स्मरेत् पंचमं वेदगर्भं तु षष्ठं च मधुसूदनं सप्तमं वासुदेवं च वराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं कृष्णमेकादशं विन्द्यात् द्वादशं श्रीधरं तथा एतानि द्वादश नामानि विष्णुप्रोक्ते विधीयते सायं प्रातः पठे नित्यं तस्य पुण्यफलं शृणु चान्द्रायणसहस्राणि कन्यादानशतानि च अश्वमेधसहस्राणि फलं प्राप्नोत्यसंशयः अमायां पौर्णमास्यां च द्वादश्यां तु विशेषतः प्रातः काले पठे नित्यं सर्वपापैः प्रमुच्यते।